सुप्रभातानि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सुधर्मां श्रोतुं मित्राणि प्रप्रथमम् इदं यूट्यूब दृश्यं दृश्यते चेत् भवान् सब्स्क्राइब करोतु पुनः नोटिफिकेशन ऑन करोतु। चलामः वयम् अद्यतनीयां वार्तां शृणुमः। स्वच्छ भारतम स्वस्थ भारतम नवदेहली 24-द्विसहस्रतमे वर्षे प्रथमतया प्रधानी स्वयं सम्मार्जनी गृहीत्वा स्वच्छ भारत अभियानम् आरभ्य सञ्चालनम् अजनयत्। गांधी जयन्त्याः पूर्वदिने भानुवासरे अन्यदभियानाय श्रीकारम् अकरोत्। व्यायामतज्ञेन अंकित भय्यन पुरिया सह स्वनिवासस्य अर्थात निवासस्य समीपे स्वच्छता एवं सेवा कार्यक्रमे भागं स्वीकृत्य स्वच्छ स्वस्थ भारताय आकारणं प्रादात्। एतन्मध्ये एतदान्दोलनं महाराष्ट्रं सपाद 9 लक्ष इति अधिकेषु लक्षाधिकेषु स्थलेषु यशस्वी रूपेण कृतम् इति केन्द्रवसते नगराभिवृद्धि सचिवालयो वदत्। अनेके केन्द्र सचिवाः अधिकारिणः गण्याः जनसामान्याः एतदभियाने करावलम्बनं कृतवन्तः। विषयद्वये अनुशासनं पालितुं न शक्तोऽहम्। एकम् आहार सेवनम् अपरं च निद्रा। समयानुसारम् आहार सेवनं कार्यम् इतोपि निद्रा अधिका कर्तव्या च वर्तते इति स्वच्छताभियाने भागं गृहीतवान्। प्रधाने व्यायामतज्ञेन भय्यनपुर्या अंकितेन सह संभाषणे एवं अभाषत। अग्रे सरामः मे श्रोतार बन्धवस्य। 3 रूप्यकाणि समस्याये 25,000 प्राप्ति। भुवनेश्वरं ग्राहकाय रूप्यकं 3 प्रत्यर्पणे कलहं कृतवान् छाया प्रतिकृति आपणिकः इदानीं 25,000 रूप्यकाणि दद्यात्। एतत् प्रकरणस्य विचारणं कृतवान् सम्बलपुरस्य मंडल ग्राहक व्याज्य परिहारायोगः यजमानाय दण्डं विधाय निर्णयं प्रादत्। मासाभ्यन्तरे प्रत्यर्पणस्य रूप्यकत्रयेण तस्मै सञ्जातायाः मानसिकयातनायाः परिहाररूपेण 25,000 रूप्यकाणि प्रदद्यात्। एवं कर्तुं विफले सञ्जाते धनपूरणपर्यन्तं वार्षिकं 9% ऋणेन सह दद्यादिति असूचयत्। एषः मम व्यक्तिगतः विचारो न सर्वेषां ग्राहकाणां जागरा विषयः। एतया घटनया अहं मानसिक वेदनां प्राप्य आयोगे आपणिकं विरुध्य आपादनं कृतम्। एतस्मिन् संघर्षे न्यायं प्राप्तवान् अहम् इति प्रफुल्ल कुरार दासो कथयत्। श्रोतारः अग्रे सरा। धन प्रत्यर्पणं विस्तीर्ण मुंबई व्यवहारात् प्रति स्वीकृतानि 2,000 मुखमूल्ययुतानि रूप्यकाणि विनिमयं कर्तुम् इतोपि 1 सप्ताहं यावत् अवधिः विस्तारिता। सेप्टेम्बर 30 समाप्तिं गतावधिं भारतीय रिजर्व बैंक इतोपि 1 सप्ताहम् अवर्धयत्। परम अक्टोबर 7 दिनाङ्कपर्यन्तं केवलं सार्वजनिकाः समीपस्थेषु वित्तकोशेषु रूप्यकविनिमयं कर्तुं प्रभवत्। तदनन्तरम् RBI कार्यालयेषु केवलं विनिमयः कर्तुं शक्यते, अन्येषु वित्तकोशेषु परिवर्तनं वा निक्षेपो वा न साध्यते इति स्पष्टतया सूचयत्। एतावता 97% रूप्यकाणि प्रत्यर्पितानि वर्तन्ते। मे श्रोतारः बन्धवस्य अग्रे सरामः। वृद्धाप्य वेतनं वर्धिष्यते। बेंगलुरु ज्येष्ठ नागरिकेभ्यः दीयमानं मासाशनम् अग्रिमे आय व्यय पत्र मंडने वर्धिष्यते इति कर्णाटक राज्यस्य मुख्यमंत्री सिद्धरामय्य अवदत्। रवींद्र कला क्षेत्रे समायोजिते विश्व ज्येष्ठ दिनाचरणे भागं मुख्यमंत्री अवहत्। तदा विविध क्षेत्राणां साधकेभ्यः ज्येष्ठेभ्यः सम्माननं कृत्वा मुख्यमंत्री अभाषत। प्रधानी मोदी विविध योजना उद्घाटयत्। राजस्थान प्रधानी मोदी चित्तौड़गढ़े 7,000 रूप्यकाणां विविध
विकास परियोजना ये आधारशिलाम् अवस्थापयत्। मेहसाना भन्तेडा गुरुदास पुराणाम् अभिवृद्धे पंचचत्वारिंशत् शतं ओ पंचचत्वारिंशत् इति सहस्र कोटि रूप्यकाणां रैल मार्ग परियोजना ये प्रधानी शिलान्यासम अकरोत्। मित्राणि पंचशतम् अधिक चतुर्सहस्र इति कोटि रूप्यकाणां रैल मार्ग परियोजना ये प्रधानी शिलान्यासम अकरोत्। प्रधानमंत्री स्वदेश दर्शन योजना अंतर्गत द्वारा विकसित प्रवास सुविधाः लोकाय समार्पय। जीवन स्तरस्य सुविधाय संकल्प नवदेहली स्थलीय प्रशासनं जनानां जीवन स्तरस्य औन्नत्याय महत्वाकांक्षिणे कार्यक्रमाय संकल्प सप्ताहाय प्रधानी नरेंद्र मोदी शनिवासरे चालनां प्रदत्त। एतद् यशसो परिशीलनाय अग्रिमे वर्षे पुनश्च कार्यक्रमोऽयम् आयोजयिष्यते इत्यवदत्। एतत् कथनेन अग्रिमवर्षे प्रचलिष्यमाणे निर्वाचने भारतीय जनता पक्षः पुनरपि अधिकारं प्राप्स्यति इति विश्वासं प्राकटयत्। अक्टोबर 3 दिनांकतः 9 दिनांकपर्यन्तं 500 स्थलेषु संकल्प सप्ताहः समाचरिष्यते। प्रतिदिनम् एकैकं ध्येयवाक्यं संकल्पस्य भविष्यति। संपूर्ण आरोग्यं पौष्टिक परिवारः स्वच्छता कृषिः शिक्षणं समृद्धिदीनमिति भूत्वा अक्टोबर 9 दिनांके सोमवासरे सप्ताहस्य साधना समारोप कार्यक्रमांगतया आचरिष्यन्ते। अग्रेसरामः। सेनायाः उद्भव योजना नवदेहली भविष्यत्काले युद्धानां सिद्धता ये प्राचीन भारतीय ग्रंथेभ्यः पाठान् ज्ञातुं जगतो द्वितीया बृहती भारतीया भूसेना योजनाम् एकां न्ययोजयत्। कौटिल्यस्य अर्थशास्त्रं कामन्दकस्य नीतिसारः तिरुवल्लुरर् कृते तिरुकुरुरुल् इत्यादिभिः ग्रन्थैः युद्धकार्यतन्त्रं राजतांत्रिकतायाः प्राचीन भारतीय तत्वशास्त्रं पुनः संशोध्य एकविंशे शतके तेषां प्रस्तुतेः संस्थापना उद्भव योजनायाः उद्देश्यमिति भूसेनायाः अधिकारिणो असूचयन्। 14 निमेषेषु रैल स्वच्छता नवदेहली जापान देशे 7 निमेषेषु बुलेट रैल यथा स्वच्छं कुर्वन्ति तथा वंदे भारत रैल यानस्य स्वच्छता 14 निमेषेषु कृता। प्रत्येकं प्रकोष्ठाय 4 कर्मकराः नियुक्ताः। एते 14 निमेषेषु संपूर्ण यानं स्वच्छीकृतवन्तः इति रेलवे सचिव अश्विन वैष्णव अवदत्। कर्मकरेभ्यः स्वच्छता विषये 1 मासतः प्रशिक्षणं दीयमानं वर्तते। अग्रे सरामः। पाक भिक्षुकानां बंधनं लाहौर विदेशेषु विद्यमानेषु भिक्षुकेषु 90% पाकिस्तानीयाः इति कथने भिक्षाटनाय सऊदी गन्तुकामाः 26 भिक्षुकाः बन्धिताः। उम्राविशा द्वारा मेक्का तीर्थयात्रा इति द्वारा सऊदीं गन्तुं सिद्धान् 26 भिक्षुकान् पाकिस्तानस्य फेडरल इन्वेस्टिगेशन एजेंसी अबध्नात्। तत्र सऊदी मध्ये भिक्षया प्राप्तस्य धनस्य अर्धभागः एतान् प्रेषिताय संस्थाय दातव्यं वर्तते इति भिक्षुका अवदन्। स्वतंत्रतया स्पर्धिष्यामहे लखनऊ बहुजन समाज पक्षस्य नायिका मायावती अब्रवीत् आगामिनि लोकसभा निर्वाचने मम पक्षः स्वतंत्रतया स्पर्धिष्यते। एनडीए कूटात् इंडिया समुदायात् च वयं समानं दूरं रक्षिष्यामः। अन्यैः प्रसार्थमाना किंवदन्ती न आकर्णनीया इति सा स्वानुयायिनो अजागरयत्। आगामिनि वर्षे भारतीय जनता पक्षं रोद्धुं सर्वैः विरोधी पक्षैः एकीभूय युद्धव्यमिति प्रयत्नं कुर्वाणान् मायावती तिरस्कृतवती। अग्रे सरामः। मे श्रोतारः प्रिय बन्धवः,
संस्कृत विद्यार्थिभ्यः पुरस्कारः प्रदत्तः मैसूरु संस्कृताध्यापक संघेन प्रौढशाला परीक्षायां संस्कृत विषये अत्युन्नतान् अंकान् प्राप्तवद्भ्यः छात्रेभ्यः पुरस्कारो प्रदत्तः। पुरस्कार प्रदान समारंभ मैसूरु नगरे महाराज प्रौढशालायां गुरुवासरे भूत्वा विद्वान् जयराम भट्ट समारंभस्य अध्यक्ष स्थानम् अलङ्कृतवान्। संस्कृत परिवीक्षकः डॉक्टर वेंकटरमण देवरू भट्टः उद्घाटनं कृतवान्। श्रीमती नागलक्ष्मीः विद्वान् श्रीपाद भट्टः विद्वान् हेरंब भट्टास्य संघस्य सम्मानं स्वीकुर्वन्। डॉक्टर एच.वी. नागराजराव प्रधान भाषणम् अकरोत्। शताधिकाः पुरस्कार भाजः तेषां पोषकाश्च उपस्थिताः। विद्वान् वेंकटरमण भट्टः समस्तं कार्यं दक्षतया निरवहत्। अग्रे सरामः। वायु भार पतनात् समुद्रः प्रक्षुब्धः कारवां। वायु भारत पतनात् अरबी समुद्र प्रक्षुब्धो भूत्वा करावली तीरस्य दक्षिण कन्नड उत्तर कन्नड उडुपी मंडलेषु अधिका वर्षा वर्तते। समुद्रे बृहत्तरंगाणाम् उद्भवो दृश्यते। तन्मध्ये महती वर्षा च। मुर्डेश्वर तीरे जीवरक्षकाणां विश्रान्त्यै स्थापितस्य गोलप्रकोष्ठस्य छदिः वायुना नीता। जीवरक्षकेभ्यः वर्षा आतपाभ्यां रक्षणं नास्ति। दिनद्वयं वर्षा भवति इति भारतीय वातावरण संस्था सूचयत्। अग्रे सरामः श्रोतार प्रिय मित्रान्। 58 इति कोटि शैवर वंचना बेंगलुरु व्हाट्सएप तंत्र संदेश द्वारा राष्ट्रं सहस्राधिकेभ्यः जनेभ्यः लघु रूपेण धन निवेशनेन लक्षाधिक रूप्यकाणां प्राप्तेः आमिषं कृत्वा 54 अधिक 800 कोटि अधिक रूप्यकाणि अपहृतवन्तम् अन्ताराष्ट्रियं साइबर वंचक जालं बेंगलुरु साइबर अपराध आरक्षकाः भञ्जन्त। एतत् सम्बन्धे वंचकानां बन्धनम् अकुर्वन्। तेन सह विविध कंपनी सम्बद्धाः 13 जंगम दूरवाण्यः 7 लैपटॉप एवं हस्तसंगणकम् एवं मुद्रकम् एकं स्वाइपिंग साधनम् एकं हार्ड डिस्क वशीकृतानि पासबुक इतराधारैः सह 84 वित्तकोशानां खाताः अन्विष्य 5 कोट्यधिक रूप्यकाणि च वशीकृतानि। अग्रे सरामः श्रोतार प्रिय बन्धवस्तु। चन्द्रयान तृतीय भारतस्य बाह्याकाश विज्ञानस्य पितामहस्य डॉक्टर विक्रम साराभाई महोदयस्य महोन्नत स्वप्नस्य दिनमिदं नैजानुष्ठानस्य षड्भ्यः दशकेभ्यः पुरा सह एतादृशं स्वप्नम् अद्राक्षि तदा अपेक्षित सम्पन्मूलाभावेऽपि आत्मविश्वासस्य दृढनिश्चयस्य उत्साहस्य च अभावो नासीत्। साराभाई वर्यस्य तथा तस्य विज्ञानिनां वृन्दस्य भारतं क्षिप्रमेव महोन्नतं स्वप्नं साधयितुं सार्थकम् अस्ति इति मोदे पुनरुवाच। राष्ट्रपतेः द्रौपदी मुर्मू महाभागा एवं अभ्यधात् चंद्रयानं तृतीय यशस्वी प्रयोगेन इसरो प्रपंचे महोन्नतं स्थानं प्राप्तवती। एतद् उड्डयनं भारतवर्षं बाह्याकाश क्षेत्रे तथा वैज्ञानिक प्रगतो कटिबद्धं वर्तते इति सकल जगतः स्पष्टयति। एतादृशं साहसं कृतवत्यै भारतीय बाह्याकाश संस्थायै अभिनन्दनानि। चन्द्रयान तृतीय कार्यक्रमः भारतस्य महत्वाकांक्षी चन्द्रान्वेषण कार्यक्रमस्य चन्द्रयानं तृतीयं श्रीहरिकोटा सतीश धवन उड्डयन केन्द्रात् 14 दिनांके अर्थात जुलाई मासस्य 14 दिनांके मध्याह्नात् परम 35 निमेषेभ्यः उत्तरं 2 समये निश्चित वेलायाम् उड्डयनं कृत्वा भूकक्ष्याम् उल्लङ्घ्य प्रस्थितो भूत्। 40 दिनेभ्यः समनन्तरम् इदं यानं चन्द्रस्य दक्षिण ध्रुव प्रदेशे सम्प्राप्नोत्। अस्य उड्डयनस्य क्षणगणना पूर्व दिनात् एव 30 होरेभ्यः पूर्वमेव क्रियमाणा वर्तते।
भारतीय बाह्याकाश संशोधन संस्थाया 15 वर्षेषु चंद्राध्ययनाय प्रेष्यमाणायं नौका तृतीया बाहुबली इति आहूयमानेन LVM तृतीया क्षिपणी उपकरणेन नीता। अस्याम् अन्तः त्रयो भागाः सन्ति। क्षिपणी यन्त्रस्य इन्धनपूरकः प्रपल्सन् गगननौकायां मुख्यं लैंडर तथा रोवर इति। अस्य गुरुत्वं 39 टन इति अस्ति। उड्डयनात् अनन्तरं 16 निमेषेषु नौका वाहकराकेट् यन्त्रतः पृथक्भूता। सा 70 अधिक 100 किलोमीटर तः 65 अधिक 300 किलोमीटर पर्यन्तं कक्षायां दीर्घवर्तुल मार्गेण भूमिं प्रदक्षिणं करोति। अगस्ट मासस्य 23तमे दिने चन्द्रस्य दक्षिण ध्रुव प्रदेशे लैंडर मन्दम् अवतरत्। 19-द्विसहस्रतमे वर्षे अथवा 21-द्विसहस्रतमे वर्षे द्वितीय चंद्रयाने मृदु अवतारणं न साधितम्। अतः तत् चंद्रयानं भागशः यशस्वी संपन्न। इसरो अध्यक्षस्य आशय। भारतीय बाह्याकाश संशोधन संस्थायाः अध्यक्ष S सोमनाथ अस्मिन् अवसरे एवम् आह चंद्रयान तृतीयस्य उड्डयनं यशस्वितया संपन्नं। तदर्थं भारतस्याभिनन्दनानि। संस्थायाः सर्वे वैज्ञानिकाः एतदर्थं तपः कुर्वन्। तदर्थम् अस्माभिः योजितरीत्या रॉकेट नौका पूर्वनिश्चित समये स्थिरकक्षायां स्थापिता। भाविषु 42 दिवसेषु लैंडर निर्विघ्नं चंद्रकक्षां प्राप्य चंद्रभूमौ मृदुतया अवतरतु इति समेषां भारत निवासिनाम् आशयः। सुहृद्भेदो नाम राजनीत्या पालितं पुंसपत्यं। डॉक्टर वीडी हेगड़े मैसूरु। केनडा देशे खलिस्तान भयोत्पादकस्य हरदीप सिंह निज्जरस्य हत्यया केनडा भारत देशो सम्प्रति दुरान्तरितो दृश्यते। निज्जरस्य हत्यायां भारतस्य गुप्तचर संस्थायाः भूमिका वर्तते इति केनडा देशस्य प्रधानिना जस्टिन ट्रूडो वर्येण दोषारोपः कृतः। हत्यायां भारत सर्वकारस्य नीतिर्नास्ति एव इति भारतस्य विदेशांग मंत्री एस जयशंकर वर्यः तं प्रत्याख्यातवान् अस्ति। केनडा देश खलिस्तान उग्रान् पालयति स्वार्थं समीहते च इति एतत् पृथक् प्रकरणमेव। ट्रूडो वर्येण भारते समारोपितं दोषं स्थापयितुं साक्ष्यम् अद्य यावत् न समर्पितम्। एतद् अन्ताराष्ट्रीय स्तरे केनडा देश भारतात् दूरीकर्तुं प्रवृत्तां भेदनीतिं दर्शयति। मित्रवान् साधयति अर्थान् दुःसाध्यान् अपि इति तदन्ताराष्ट्रीय स्तरे मित्रवतो मोदीवर्यस्य सद्व्याख्यानमिव तिष्ठति। तद असहमानाः भारतशत्रवः येन केन प्रकारेण नेपालं श्रीलङ्कां केनडा देशं वा दूरीकर्तुं तदनु भारतं दुर्बलीकर्तुं च यत्मानाः सन्ति इति प्रतिभाति। यूरोपीय देशाः भारतस्य सुहृदो भूत्वा एव तिष्ठाः सन्ति। अमेरिका देशः तु भारतेन सह मित्रभावं संरक्षितुम् इच्छति। भारतं तु रष्या अमेरिका देशयोः समीकृतं सम्बन्धम् इच्छति। एवं स्थिते सुहृद्भेद एव भारतशत्रूणां हस्ते स्थितं शस्त्रं भवति। स्व-अस्तित्वं रक्षितुं बाह्यैः शत्रुभिः सह योद्धव्यम् एव। तान् विरुध्य योद्धव्यम् एव। मम अपराधो नास्ति इति मत्वा तूष्णीं स्थातुं नोचितम्। अतः मित्रभेदो नाम कुटिल राजनीत्याः सुपुत्र इति वदामः। अग्रे सरामः में श्रोतार प्रिय मित्र। एशियन स्पर्धायां कन्नडिगाः हांगझौ चीना एशियन क्रीडा स्पर्धायां भारतस्य पदक मृगया अग्रे गच्छन्ति इति वर्तते। शनिवासरे कर्णाटकस्य क्रीडालवः उत्तमम् उपायनं प्रादुः। कोडगु मंडलस्य अनुभवी टेनिस क्रीडालुः रोहन बोप्पणः ऋतुजा भोसले च मिश्रोभय विभागे स्वर्णपदकं राज्यस्य लक्ष्य वेदिका TS दिव्या सरवजोत सिंहेन सह मिश्र विभागे रजत पदकद्वयं प्राप्नुताम्। बैडमिंटन
विभागे मिथुन मंजुनाथ साई प्रतिकाभ्यां सह भारतस्य पुरुषगणः अन्तिमप्रवेशे स्वर्णपदकनिरीक्षायां वर्तते। गोल्फ क्रीडायाम् अदिति अशोकः स्वर्णपदक प्राप्तो अग्रे वर्तते। भारतं 10 स्वर्ण 14 रजत 24 कांस्य पदकैः पदकपट्टिकायां चतुर्थस्थाने वर्तते। भारतं सोमवासर पर्यन्तं 55 पदकानि सम्प्राप्य विक्रम असाधयत। अग्रेसरामः श्रोतारः प्रिय मित्राणि अत्रैव विरमामः वयं। मिलामः पुनः अभिनवार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतम्। नमो नमः।